हरिः ओम्। संस्कृतानुरागिणः सहृदयाः भारतीयवैदिकपरम्परायाः संरक्षणार्थं संवर्धनार्थं अनुवर्तनार्थं च अत्र मया कश्चन चिक्रोडप्रयासः क्रियमाणः वर्तते। जनेषु विद्यमानस्य विज्ञानस्य अर्थात् विशिष्टज्ञानस्य प्रकाशनार्थं प्रदीपनार्थं वा प्रश्नाः सन्ति। अत्र एतस्य विप्रप्रश्नाः इति संक्षिप्तनाम दत्तं मया। अत्र 20 प्रश्नाः सन्ति। प्रत्येकं प्रश्नस्य उत्तरं चिन्तयितुं 20 क्षणात्मकः 20 सेकेण्ड्स् कालः वर्तते। साहाय्यार्थं अ इ उ ऋ इति 4 विकल्पाः अपि भवन्ति। यदा प्रश्नाः आगच्छन्ति तदा विकल्पाः अपि आगच्छन्ति। भवन्तः समीचीनं विकल्पं चित्वा एकस्मिन् पत्रे पुस्तके वा लिखन्तु। अनन्तरम् उत्तरमपि परिशीलयन्तु। अन्ते युष्माभिः कति साधूत्तराणि दत्तानि इति प्रतिस्पन्दमञ्जूषायाम् अवश्यं लिखन्तु। कुतो विलम्बः? शुभमस्तु। आरम्भं कुर्मः। अत्र अस्ति प्रप्रथमः प्रश्नः। भारतीयकालमानस्य अनुसारं संवत्सराणां संख्या भारतीयकालमानस्य अनुसारं संवत्सराणां संख्या कति इति। अत्र विकल्पाः सन्ति 4। चिन्वन्तु। अ 6, इ 12, उ 30, ऋ 16। संवत्सराणां संख्या कति? चिन्तनकालः अभवत्। इदानीम् उत्तरं पश्यामः। अ 6 इति साधूत्तरं 6 संवत्सराणि भवन्ति। अस्तु, इदानीं द्वितीयः प्रश्नः अत्र आगतः अस्ति। स्वधर्मे निधनं श्रेयः इति वाक्यं कस्मिन् ग्रन्थे अस्ति? बहु प्रसिद्धं वाक्यमिदम्। अत्र सन्ति 4 विकल्पाः। अ मनुस्मृतौ, इ रामायणे, उ भगवद्गीतायां, ऋ भागवते। स्वधर्मे निधनं श्रेयः इति प्रसिद्धं वाक्यं कस्मिन् ग्रन्थे अस्ति? उत्तरं चिन्वन्तु, लिखित्वा सिद्धाः भवन्तु। अस्तु, चिन्तनावकाशः अभवत्। इदानीम् उत्तरं पश्यामः। ओ भगवद्गीतायां विद्यते बहु प्रसिद्धम् इदं वाक्यं स्वधर्मे निधनं श्रेयः इति। अस्तु, तृतीयः प्रश्नः अत्र भवति। ब्रह्मणः अङ्कात् एतस्य महर्षेः जन्म अभवत्। चतुर्मुखस्य ब्रह्मणः अङ्कात् एतस्य जन्म अभवत्। कस्य जन्म? अत्र सन्ति 4 विकल्पाः। पश्यन्तु। अ विश्वामित्रस्य, इ वसिष्ठस्य, उ गौतमस्य, ऋ नारदस्य। ब्रह्मणः अङ्कात् कस्य जन्म अभवत्? शीघ्रम् उत्तरं चित्वा लिखित्वा सिद्धाः भवन्तु। 20 क्षणात्मकः चिन्तनकालः अतीतः अस्ति। इदानीं साधूत्तरं पश्यामः। ऋ नारदस्य जन्म अभवत् ब्रह्मणः अङ्कात् इति। अस्तु, चतुर्थं प्रश्नं पश्यामः। अत्र वर्तते अष्टाङ्गयोगस्य अन्तिमस्थितिः का? अष्टाङ्गयोगस्य अन्तिमस्थितिः का? अत्र सन्ति साहाय्यार्थं 4 विकल्पाः। अ यमः, इ नियमः, उ समाधिः, ऋ प्राणायामः। अष्टाङ्गयोगस्य अन्तिमस्थितिः का भवति? शीघ्रं चिन्तनं कुर्वन्तु। चिन्तनसमयः अभवत्। इदानीम् उत्तरं पश्यामः। साधूत्तरं भवति उ समाधिः इति। यमः, नियमः इत्यादि
अष्टाङ्गयोगक्रमः भवति, तत्र अन्तिमस्थितिः भवति समाधिः। अस्तु, इदानीं पञ्चमः प्रश्नः अत्र भवति। प्रश्नः एवं वर्तते, पुष्पबाणः इति प्रसिद्धः कः? कः प्रसिद्धः भवति पुष्पबाणः इति? अत्र सन्ति चत्वारः विकल्पाः, साधूत्तरं चिन्वन्तु शीघ्रम्। अ इन्द्रः वा, इ मन्मथः वा, उ कृष्णः वा, ऋ कुबेरः वा, पुष्पबाणः कः? चिन्तनार्थं 20 क्षणात्मकः कालः दत्तः अस्ति, सः अतीतः। इदानीं समीचीनम् उत्तरं पश्यामः। इ मन्मथः इति समीचीनम् उत्तरं भवति। साधूत्तरं पुष्पबाणः इति प्रसिद्धः भवति मन्मथः। षष्ठः प्रश्नः अत्र वर्तते, लिङ्गाष्टकम् इति स्तोत्रे कति श्लोकाः भवन्ति इति प्रश्नः। अत्र सन्ति चत्वारः विकल्पाः, चिन्तनार्थं 20 क्षणात्मकः कालः। अ 10, इ 8, उ 9, ऋ 11। कति श्लोकाः भवन्ति लिङ्गाष्टकम् इति स्तोत्रे? शीघ्रं चिन्वन्तु, सिद्धाः भवन्तु। चिन्तनसमयः अभवत्। इदानीम् उत्तरं पश्यामः। अत्र वर्तते इ इति समीचीनम् उत्तरं। लिङ्गाष्टकं नाम्नि एव वर्तते, अष्टकं नाम 8 श्लोकानां समूहः भवति। अस्तु, इदानीं सप्तमः प्रश्नः अत्र विद्यते, सरस्वत्याः वीणायाः नाम किं? प्रश्नः। अत्र चिन्तनार्थं समयः अस्ति 20 क्षणात्मकः कालः। चत्वारः विकल्पाः, साहाय्यार्थम् अ सुनादा, इ महती, उ सरसी, ऋ कच्छपि। सरस्वत्याः विद्याधिदेवतायाः सरस्वत्याः वीणायाः नाम किम्? चिन्तनार्थं समयः दत्तः आसीत्, सः अतीतः। इदानीं किं भवति साधु उत्तरम् इति पश्यामः। अत्र दर्शयामि, ऋ कच्छपि इति अस्ति। पश्यन्तु, सरस्वत्याः वीणायाः नाम भवति कच्छपि इति, नारदस्य वीणायाः नाम भवति महती इति। अस्तु, इदानीम् अग्रिमं प्रश्नं वयं पश्यामः। अष्टमः प्रश्नः अस्ति, एषा ऋषिपत्नी स्वशक्त्या त्रिमूर्तीन् शिशुरूपेण परिवर्तितवती। तर्हि का सा ऋषिपत्नी? ब्रह्मविष्णुमहेश्वरान् एव शिशुरूपेण परिवर्तितवती स्वतपश्शक्त्या। अस्तु, चिन्तनसमयः आरब्धः अस्ति। अत्र सन्ति चत्वारः विकल्पाः, अ गौतमी, इ अरुन्धती, उ अनसूया, ऋ मैत्रेयी। एतासु सा ऋषिपत्नी का, या च त्रिमूर्तीन् शिशुरूपेण परिवर्तितवती? चिन्तनसमयः अभवत्। पश्यामः अत्र उत्तरम्। उ अनसूया इति समीचीनम् उत्तरं भवति। अस्तु, अग्रिमः नवमः प्रश्नः अत्र वर्तते, काञ्ची इति क्षेत्रस्य प्रधानदेवता का? काञ्ची इति क्षेत्रस्य देवता अस्ति का? चिन्तनकालः आरब्धः। अ कामाक्षी, इ मीनाक्षी, उ काली, ऋ शारदा। काञ्ची इति क्षेत्रस्य देवता। सम्यक् चिन्तनं कुर्वन्तु, योग्यम् उत्तरं चित्वा लिखित्वा सिद्धाः भवन्तु। युष्माकं चिन्तनकालः अभवत्। इदानीं पश्यामः। अत्र वर्तते समीचीनम् उत्तरम्, अ कामाक्षी भवति काञ्ची क्षेत्रस्य देवता। अस्तु, दशमः प्रश्नः अत्र वर्तते युष्माकं पुरतः। सूतपुराणिकः इति कः प्रसिद्धः? सूतपुराणिकः इति नाम्ना प्रसिद्धः अस्ति कश्चन, सः कः? चिन्तनम् आरब्धम्। इदानीम् अत्र साहाय्यार्थं चत्वारः विकल्पाः अपि सन्ति। अ वैशम्पायनः, इ रोमहर्षणः, उ मार्कण्डेयः, ऋ वेदव्यासः।
सूतपुराणिकः इति कः प्रसिद्धः? चिन्तनं कुर्वन्तु, उत्तरं चित्वा सिद्धाः भवन्तु। ओह, समयः अतीतः अस्ति, पश्याम इदानीं किं भवति साधूत्तरमिति। ई रोमहर्षणः इत्येव साधूत्तरं, सः सूतपुराणिकः इति प्रसिद्धः अस्ति। अस्तु, 11 प्रश्नः, सिद्धाः भवन्तु। अत्र प्रश्नः आगतः अस्ति, शङ्करभगवत्पादैः स्थापितानि आम्नायपीठानि कति भवन्ति? शङ्करभगवत्पादैः स्थापितानि आम्नायपीठानि कति सन्ति इत्येव प्रश्नः। 4 विकल्पाः: अ 7, इ 8, उ 4, ऋ 5। 20 क्षणात्मकः कालः अस्ति। चिन्तनं कुर्वन्तु, उत्तरं लिखित्वा सिद्धाः भवन्तु। चिन्तनार्थं 20 क्षणात्मककालः दत्तः आसीत्, सः अतीतः अस्ति। इदानीम् उत्तरं द्रष्टुं समयः आगतः अस्ति। पश्यामः। उ 4 इति साधूत्तरं भवति। शङ्करभगवत्पादैः 4 आम्नायपीठानि पूर्वस्यां, दक्षिणस्यां, पश्चिमायाम्, उत्तरस्यां च दिशि स्थापितानि भवन्ति। अस्तु, अग्रिमः प्रश्नः अत्र भवति। 12 प्रश्नः, अर्जुनस्य शङ्खस्य नाम किम् इति बहु सुलभः प्रसिद्धः च प्रश्नः। 4 विकल्पाः भवन्ति। चिन्तनं कुर्वन्तु। अ पाञ्चजन्यम्, इ पौण्ड्रः, उ धनञ्जयः, ऋ अनन्तविजयः। पूर्वम् एतादृशः प्रश्नः आसीत्। अस्तु, समयः अतीतः, उत्तरं पश्यामः। उ धनञ्जयः भवति अर्जुनस्य शङ्खस्य नाम। इदानीं 13 प्रश्नः अत्र भवति। वसुदेवस्य सहोदरा का? वसुदेवः भवति, तस्य सहोदरा का? अस्तु, अत्र विद्यन्ते 4 विकल्पाः। अ वासवी, इ देवकी, उ पृथा, ऋ गान्धारी। वसुदेवस्य सहोदरा अथवा तस्य भगिनी का? चिन्तनावकाशः दत्तः आसीत्, सः अतीतः अस्ति। उत्तरं पश्यामः। साधूत्तरं भवति पृथा अथवा कुन्ती इति वसुदेवस्य सहोदरा आसीत् सा। अस्तु, अग्रिमं प्रश्नम् अत्र पश्यामः। पश्यन्तु, अत्र चन्द्रमौली इति कस्य देवस्य नाम? चन्द्रमौली इति कस्य देवस्य नाम भवति? सुप्रसिद्धः प्रश्नः। 4 विकल्पाः। अ शक्रस्य, इ शिवस्य, उ अग्निदेवस्य, ऋ विष्णोः। चन्द्रमौली इति कस्य देवस्य नामधेयः भवति? शीघ्रं चिन्वन्तु। चिन्तनकालः अतीतः। इदानीम् उत्तरं पश्यामः। अत्र भवति समीचीनम् उत्तरम् इ शिवस्य, शिवस्य शङ्करस्य च। शिवस्य नाम भवति चन्द्रमौली इति। चन्द्रः मौलौ यस्य सः, यस्य मौलौ शेखरे चन्द्रः भवति, सः चन्द्रशेखरः अथवा चन्द्रमौलिः इति प्रसिद्धः। अस्तु, इदानीम् अग्रिमः 15 प्रश्नः अत्र वर्तते। पाट्ना इति नगरस्य पूर्वतनं नाम किम् अस्ति? नाम इदानीं पाट्ना इति प्रसिद्धं यत् नगरम् अस्ति, तस्य पूर्वतनं नाम किम् आसीत्? अत्र सन्ति विकल्पाः। अ पाटलिपुत्रम्, इ अमरावती, उ उज्जयिनी, ऋ हस्तिनावती। पाट्ना इति अधुनातनकालनाम वर्तते, तस्य पूर्वतनं नाम किम् आसीत्? चिन्तनं कुर्वन्तु, सिद्धाः भवन्तु। समयः अतीतः अस्ति। पश्यामः किं भवति साधूत्तरमिति। अ पाटलीपुत्रम् इति समीचीनम् उत्तरं भवति। पाट्ना इति यत् प्रसिद्धं नगरं वर्तते, अधुना तस्य नगरस्य नाम पूर्वं पाटलीपुत्रम् इत्यासीत्। अस्तु,
अग्रिमः प्रश्नः अत्र भवति। षोडशः प्रश्नः अत्र वर्तते। पाण्डवानां पुरोहितः कः? पाण्डवानां पुरोहितः कः आसीत्? अस्तु, अत्र चत्वारः विकल्पाः भवन्ति। अ गौतमः, इ कृपाचार्यः, उ भारद्वाजः, ऋ धौम्यः। पाण्डवानां पुरोहितः कः? शीघ्रं शीघ्रं चिन्तनं कृत्वा उत्तरं लिखित्वा सिद्धाः भवन्तु। चिन्तनसमयः अभवत्। पश्यामः किं भवति अत्र साधूत्तरमिति। ऋ धौम्यः भवति पाण्डवानां पुरोहितः। अस्तु, इदानीं 17 प्रश्नः युष्माकं पुरतः अत्र अस्ति। भागवतपुराणस्य रचयिता कः? भागवतपुराणं प्रसिद्धमस्ति, तस्य रचयिता अथवा निर्माता कः? अत्र सन्ति 4 विकल्पाः। अ नारदः, इ वेदव्यासः, उ याज्ञवल्क्यः, ऋ वैशम्पायनः। एतेषु विकल्पेषु कः विकल्पः साधूत्तररूपेण भवति इति सिद्धाः भवन्तु लिखित्वा। अस्तु, पश्यामः इदानीं साधूत्तरम्। इ वेदव्यासः भवति अत्र भागवतपुराणस्य रचयिता। 18 पुराणानां कर्ता भवति सत्यवतीसुतः वेदव्यासः। अस्तु, अभिनन्दनानि। इदानीम् अग्रिमः प्रश्नः 18। त्रिपिटकानि कस्य धर्मस्य पवित्रग्रन्थाः भवन्ति? त्रिपिटकानि कस्य धर्मस्य पवित्रग्रन्थाः? चिन्तनार्थं समयावकाशः आरब्धः। अ जैन, इ बौद्ध, उ हिन्दू, ऋ सिक्ख। त्रिपिटकानि कस्य धर्मस्य पवित्रग्रन्थाः? शीघ्रं शीघ्रं चिन्वन्तु, उत्तरं लिखित्वा सिद्धाः भवन्तु। साधूत्तरं भवति इ बौद्धधर्मस्य पवित्रग्रन्थाः भवन्ति त्रिपिटकानि। अस्तु, इदानीं 19 प्रश्नः अत्र वर्तते। दशरथस्य प्रधानमन्त्री कः? दशरथस्य बहवः अमात्याः अथवा मन्त्रिणः आसन्, सचिवाः आसन्, प्रसिद्धाः एव। तत्र प्रधानः कश्चन आसीत्, तस्य नाम किम्? अत्र भवन्ति 4 विकल्पाः। साधूत्तरं चिन्वन्तु। अ रोमपादः, इ भरद्वाजः, उ वसिष्ठः, ऋ सुमन्त्रः। दशरथस्य प्रधानामात्यः कः? चिन्तनं कुर्वन्तु। उत्तरं लिखितम् इति भावयामि। पश्यामः साधूत्तरं किं भवेत् इति। ऋ सुमन्त्रः भवति दशरथस्य प्रधानः सचिवः अथवा प्रधानः मन्त्री। सः अत्यन्तश्रेष्ठः मन्त्री आसीत्। अस्तु, इदानीम् अन्तिमः 20तमः प्रश्नः अत्र वर्तते। पतञ्जलिमहर्षिः कस्य अवतारः इति कथ्यते? पतञ्जलिमहर्षिः कस्य देवस्य अवतारः इति कथ्यते? पश्यामः अत्र 4 विकल्पाः सन्ति। अ गरुडस्य, इ वायुदेवस्य, उ आदिशेषस्य, ऋ अग्निदेवस्य। पतञ्जलिमहर्षिः कस्य अवतारः इति कथ्यते? चिन्तनं कुर्वन्तु। युष्माकं चिन्तनकालः अतीतः भवति इदानीम्। आम्, अभवत्। इदानीम् उत्तरं पश्यामः। अत्र भवति साधूत्तरम् उ आदिशेषस्य। पतञ्जलिमहर्षिः आदिशेषस्य अवतारः इति कथ्यते। पश्यन्तु इदानीं भवन्तः कति अङ्कान् प्राप्तवन्तः इति। अस्तु, अभिनन्दनानि ये सम्यक् उत्तरं लिखितवन्तः, प्रयत्नं कृतवन्तः। एवमेव सदापि प्रयत्नं कुर्वन्तु। वयं तावत् अस्माकं वैदिकपरम्परायाः रक्षणार्थम् अनवरतं प्रयत्नं कुर्मः। पुनश्च अस्माकं मन्त्रः सदापि भवतु। वदामि संस्कृतं, नमामि भारतम्। धन्यवादः। पुनर्मिलामः।